श्रीमद् वाल्मीकि रामायणं बालकाण्डं षट्षष्टितमः सर्गः। परेद्युर्गादेयो जनकं राघवयोर्धनुर्दिदृक्षा बबोधय जनकोऽपि धनुप्रभावं प्रस्तुत्य तत्प्राप्तिं सीताप्राप्तिं च निवेद्य तदनुरारोपणे रामाय सीताप्रदानं प्रतिजज्ञे। ततः प्रभाते विमले कृतकर्मा नराधिपः विश्वामित्रं महात्मानं माजुहावस राघवं। तमर्चयित्वा धर्मात्मा शास्त्रदृष्टेण कर्मणा राघवौ च महात्मानौ तदा वाक्यमुवाचः। भगवन् स्वागतं तेस्तु किं करोमि तवानघ। भवानाज्ञापयतु माम् आज्ञाप्यो भवता ह्यहम्। एवमुक्तः स धर्मात्मा जनकेन महात्मना प्रत्युवाच मुनिश्रेष्ठो वाक्यं वाक्यविशारदः। पुत्रौ दशरथस्येमौ क्षत्रियौ लोकविश्रुतौ द्रष्टुकामौ धनुश्रेष्ठं यदेतत्त्वयि तिष्ठति। एतद् दर्शय भद्रन्ते कृतकामौ नृपात्मजौ दर्शनादस्य धनुषो यथेष्टं प्रतियास्यतः। एवमुक्तस्तु जनकः प्रत्युवाच महामुनिं श्रूयतामस्य धनुषो यदर्थमिह तिष्ठति। देवरात इति ख्यातो निमेर्ज्येष्ठो महीपतिः न्यासोऽयं तस्य भगवन् हस्ते दत्तो महात्मनः। दक्षयज्ञवधे पूर्वं धनुरायं यद्वीर्यवान् विध्वस्य त्रिदशान् रोषात् सलीलम् इदमब्रवीत्। यस्मात् भागार्भिनो भागं न कल्पयत मे सुराः। वराङ्गानि महार्हाणि धनुषा शातयामि वः। ततो विमनसः सर्वे देवा वै मुनिपुङ्गव प्रसादयन्त देवेशं तेषां प्रीतो भवद्भवः। प्रीतियु तस्तु सर्वेषां ददौ तेषां महात्मनां। तदेतद्देवदेवस्य धनुरत्नं महात्मनः। न्यासभूतं तदा न्यस्तम् अस्माकं पूर्वजे विभौ। अथ मे कृषतक्षेत्रं लाङ्गलादुत्तिथा ततः। क्षेत्रं क्षोधयता लब्धा नाम्ना सीतेति विश्रुता भूतलादुत्थिता सा तु व्यवर्धत ममात्मजा। वीर्यशुल्केति मे कन्या स्थापितेयं अयोनिजा भूतलादुत्थितां तां तु वर्धमाना ममात्मजाम्। वरयामासुरागत्य राजानो मुनिपुङ्गव तेषां वरयतां कन्यां सर्वेषां प्रतिवीक्षिताम्। वीर्यशुल्केति भगवन् न ददामि सुतामहं। ततः सर्वे नृपतयः समेत्य मुनिपुङ्गव मिथिलामप्युपागम्य वीर्यं जिज्ञासवस्तदा तेषां जिज्ञासमानानां शैवं धनुरुपाहृतं। नशेकर्ग्रहणे तस्य धनुषस्तोलनेऽपि वा तेषां वीर्यवतां वीर्यम् अल्पं ज्ञात्वा महामुने प्रत्याख्याता नृपतस्य तन्निबोधन तपोधन। ततः परमकोपेन राजानो मुनिपुङ्गव अरुन्धन्मिथिलां सर्वे वीर्यसन्देहमागताः। आत्मानम् अवधूतं मे विज्ञाय नृपपुङ्गवाः रोषेण महता विष्ठा पीडयन्मिथिलां पुरीम्। ततः संवत्सरे पूर्णे क्षयं यातानि सर्वशः साधनानि मुनिश्रेष्ठ ततोऽहं भृशदुःखितः। ततो देवगणान् सर्वान् त्रिपदा त्रि
तपसाहं प्रसादयं ततो देवगणान् सर्वान् तपसाहं प्रसादयं तदुश्च परमप्रीतः चतुरङ्गबलं सुराः ततो भग्ना नृपतयो हन्यमानादिशो ययुः अवीर्यावीर्यसन्दिग्धा सामात्या पापकारिणः तदेतन्मुनिशार्दूलधनुः परमभास्वरं रामलक्ष्मणयोश्चापि दर्शयिष्यामि सुव्रत यद्यस्य धनुषो रामः कुर्यादारोपणं मुने सुतामयो निजां सीतां दद्यां दाशरथेरहम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे षट्षष्टितमः सर्गः।